षष्टितमः सर्गः। कुम्भकर्णप्रबोधः। स प्रविश्य पुरीं लङ्कां रामबाणभयार्दितः भग्नदर्पस्तदा राजा बभूव व्यथितेन्द्रियः मातङ्ग इव सिंहेन गरुडेनैव पन्नगः अभिभूतो भवद्राजा राघवेण महात्मना ब्रह्मदण्डप्रकाशानां विद्युत्सदृशवर्चसां स्मरन् राघवबाणानां विव्यथे राक्षसेश्वरः स काञ्चनमयं दिव्यमाश्रित्य परमासनं विप्रेक्षमाणो रक्षांसि रावणो वाक्यमब्रवीत् सर्वं तत्खलु मेघमोघं यत्तत्त्वं परमं तपः यत्समानो महेन्द्रेण मानुषेणास्मि निर्जितः इदं तद्ब्रह्मणो घोरं वाक्यं मामभ्यपुस्थितं मानुष्येभ्यो विजानीहि भयं त्वमिति तत्तथा देवदानवगन्धर्वैर्यक्षराक्षसपन्नगैः अवध्यत्वं मया प्राप्तं मानुषेभ्यो न याचितं विदितं मानुषं मन्ये रामं दशरथात्मजम् इक्ष्वाकुकुलनाथेन अनरण्येन यत्पुरा उत्पत्स्यते हि मद्वंशे पुरुषो राक्षसाधमा यस्त्वां सपुत्रं सामात्यं सबलं साश्वसारथिं निहनिष्यति संग्रामे त्वां कुलाधमदुर्मते शप्तोऽहं वेदवत्या च यदा सा धर्षिता पुरा सेयं सीता महाभागा जाता जनकनन्दिनी उमानन्दीश्वरश्चापि रम्भा वरुणकन्यका यथोक्तास्तन्मया प्राप्तं न मिथ्या ऋषिभाषितम् एतदेवाभ्युपागम्य यत्नं कर्तुमिहार्हता राक्षसाश्चापि निष्ठन्ठो चर्या गोपुरमूर्धसो स च प्रतिमगम्भीरो देवदानवदर्पः ब्रह्मशापाभिभूतस्तु कुम्भकर्णो विबोध्यतां स पराजितमात्मानं प्रहस्तञ्च न शोधितं ज्ञात्वा रक्षोबलं भीममादिदेश महाबलः द्वारेषु यत्नः क्रियतां प्राकारश्चिधैरुह्यतां निद्रावशसमाविष्टः कुम्भकर्णो विबोध्यतां सुखं स्वपिति निश्चिन्तः कालोपहतचेतनः नवषट्सप्तचाष्टौ च मासान् सवपिति राक्षसः मन्त्रयित्वा प्रसुप्तोऽयमितस्तु नवमेहनि तन्तु बोधयत क्षिप्रं कुम्भकर्णं महाबलं स तु सङ्ख्ये महाबाहुः ककुदः सर्वरक्षसां वानरान् राजपुत्रो च क्षिप्रमेव व्यधिष्यति एष केतुः परःसङ्ख्ये मुख्यो वै सर्वरक्षसां कुम्भकर्णः सदाशेते मूढो ग्राम्यसुखेरतः रामेण हि निरस्तस्य सङ्ग्रामेऽस्मिन् सुदारुणे भविष्यति न मे शोकः कुम्भकर्णे विबोधिते किं करिष्याम्यहं तेन शक्रतुल्यबलेन हि ईदृशे व्यसने प्राप्ते यो न साख्याय कल्पते ते तु तद्वचनं श्रुत्वा राक्षसेन्द्रस्य राक्षसाः जग्मुः परमसम्भ्रान्ताः कुम्भकर्णनिवेशनं ते रावणसमादिष्टा मांसशोणितभोजनाः गन्धमाल्यां सदा भक्ष्यानादाय सहसा ययुः तां प्रविश्य महाद्वारां सर्वतो योजनायतां कुम्भकर्णगुहां रम्यां सर्वगन्धप्रवाहिनीं कुम्भकर्णस्य निःश्वासादवधूता महाबलाः प्रतिष्ठमाना कृच्छ्रेण यत्नात् प्रविविशुर्गुहां तां प्रविश्य गुहां रम्यां शुभां काञ्चनकुट्टिमां ददृशोर्नैरृतव्याघ्रं शयानं भीमदर्शनं ते तु तं विकृतं स्वप्तं विकीर्णमिव पर्वतं कुम्भकर्णं महानिद्रं सहिताः प्रत्यबोधयन् ऊर्ध्वरोमाञ्चिततनं श्वसन्तमिव पन्नगं त्रासयन्तं महाश्वासैः शयानं भीमदर्शनं भीमनासापुटन्तं तु पातालविपुलाननं शय्यायां न्यस्तसर्वाङ्गं मेदोरुधिरगन्धिनं काञ्चनाङ्गदनन्दाङ्गं किरीटिनमरिन्दमं तादृशर्नैरृताव्याघ्रं कुम्भकर्णं महाबलं ततश्चक्रुर्महात्मानः कुम्भकर्णाकृतस्तदा मांसानां मेरुसङ्काशं राशिं परमतर्पणं मृगाणां महिषाणां च वराहाणां च सञ्चयान् चाक्रुर्नैरृतशार्दूला राशिमन्नस्य चाद्भुतं ततः शोणितकुम्भांश्च मध्याह्ने विविधानि च पुरस्तात् कुम्भकर्णस्य चक्रुस्त्रिदशशत्रवः लीलिपुश्च परार्ध्येन चन्दनेन परन्तपं दिव्यैराच्छादयामासुः माल्यैर्गन्धैः सुगन्धिभिः धूपं सुगन्धं ससृजुः तुष्टुभुश्च परन्तपं जलदा इव चोन्नेधुर्यातु धानास्ततस्ततः शङ्खानापूरयामासुः शशाङ्कसदृशप्रभान् तुमुलं युगपच्छापि विनेदुश्चाप्यमर्षिताः नेतुरास्फोटयामासुः चक्षुपुस्ते निशाचराः कुम्भकर्णनिबोधार्थं चक्रुस्ते विपुलां स्वनं सशङ्खभेरी पणवप्रणनादमास्फोटिकत्वेलितसिंहनादं दिशो द्रवन्तस्त्रिदिवं किरन्तः श्रुत्वा विहङ्गाः सहसा निपेतुः यथा वृषं तैर्निनदैर्महात्मानकुम्भकर्णो बबुधे प्रसुप्तः ततो भुसुण्डीर्मुसलानि सर्वे रक्षोगणास्ते जगृहुर्गदाश्च तं शैलशृङ्गैर्मुसलैर्गदाभिर्वृक्षस्थले मुद्गरमृष्टिभिश्च सुखप्रसुप्तं भुवि कुम्भकर्णं रक्षांस्युतग्राणि च जग्नुः तस्य निःश्वासवातेन कुम्भकर्णस्य रक्षसः राक्षसा बलवन्तोऽपि स्थातुं नाशक्नुवन् पुरः ततः परिहितागाढं राक्षसा भीमविक्रमाः मृदङ्गप्रणवान् भेरीः शङ्खकुम्भगणांस्तदा दशराक्षससाहस्रायुगपत् पर्यवादयन्
नीलाञ्जनचयाकारास्ते ते तु प्रत्यबोधयन्न अभिघ्नन्तो न दन्तश्च नैव संविदेतु सः यदा चैनन्न शेकुस्ते प्रतिबोधयुतं तदा ततो गुरुतरं यत्नं दारुणं समुपाक्रमन्न आश्वानुष्ट्रान् खरान्नागान् जिघ्नुर्दण्डशकरांशुकैः भेरीशङ्खमृदङ्गाश्च सर्वप्राणैरवादयन् निजघ्नुश्चास्य गात्राणि महाकाष्ठकटङ्करैः मुद्गरैर्मुसलैश्चैव सर्वप्राणसमुच्चितैः तेन शब्देन महता लङ्का समभिपूरिता सा पर्वतवना सर्वा सोऽपि नैव प्रबुध्यते ततः सहस्रं भैरीणां युगवत्समनान्यता मुष्टकाञ्चनकोणानामासक्तानां समन्ततः एवमप्यति निद्रस्तो यदा नैव प्रबुध्यते शापस्य वशमापन्नस्ततः क्रुद्धा निशाचराः महाक्रोधसमाविष्टाः सर्वे भीमपराक्रमाः तद्रक्षोभोधयिष्यन्तश्चक्रुरन्ये पराक्रमम् अन्ये भैरीः समाजग्नुः अन्ये चक्रुर्महास्वनं केशानन्ये प्रलुलुपुः कर्णावन्ये दशन्ति च उदकुम्भशतान्यन्ये समसिञ्चन्दकर्णयोः न कुम्भकर्णः प्रस्पन्दे महानिद्रावशङ्गतः अन्ये च बलिनस्तस्य कूटमुद्गरपाणयः मूर्ध्नि वक्षसि गात्रेषु पातयन् कूटमुद्गरान् रज्जुबन्धनबद्धाभिः शतग्निभिश्च सर्वतः वध्यमानो महाकायो न प्राबुध्यत राक्षसः वारणानां सहस्रं तु शरीरस्य प्रधावितं कुम्भकर्णस्ततो बुद्धः स्पर्शं परमबुद्ध्यतः सपात्यमानैर्गिरिशृङ्गवृक्षैराचिन्तयन् स्तान् विपुलान् प्रहारान् निद्राक्षयात् क्षुद्भयपीडितश्च विजृम्भमाणः सहसोत्पपातासनाकभोगाचलशृङ्गकल्पौ विक्षिप्य बाहु गिरिशृङ्गसारौ विवृत्य वक्त्रं बडभावमुखाभं निशाचरोऽसौ विकृतं जृम्भे तस्य जाजृम्भमाणस्य वक्त्रं पातालसन्निभं ददृशे मेरुशृङ्गाग्रे दिवाकर इवोदितः स जृम्भमाणोऽतिबलः प्रतिबुद्धो निशाचरः निःश्वासश्चास्य जञ्जज्ञे पर्वतादिव मारुतः रूपमुत्तिष्ठतस्य कुम्भकर्णस्य तद्भवौ तापन्ते सबलाकस्य मेघस्येव विवर्षतः तस्य दीपाग्निसदृशे विद्युत्सदृशवर्चसि तदृशा ते महानेत्र दीप्ता इव महाग्रहौ ततस्त्वदर्शयन् सर्वान् भक्ष्यांश्च विविधान् बहून् वराहान् महिषांश्चैव स बभक्ष महाबलम् अदन् बुभुक्षितो मां संशोणितं त्रिषितं पिबन् मेदः कुम्भांश्च मद्यं च पपौ शक्ररिपुस्तदा ततस्तृप्त इति ज्ञात्वा समुत्पेतुर्निशाचराः शिरोभिश्च प्रणम्यैनं सर्वतः पर्यपारयन् निद्राविशदनेत्रस्तु कलुषीकृतलोचनः चारयन् सर्वतो दृष्टिं तान् ददर्श निशाचरान् स सर्वान् सान्त्वयामास नैरृतान्नैरृतर्षभः बोधान् विस्मितकश्चापि राक्षसानिदमब्रवीत् किमर्थमाहद्वावृत्य भवद्भिः प्रतिबोधितः काचित् सुकुशलं राज्ञ भयं वा नेह किञ्चन अथवा ध्रुवमन्येभ्यो भयं परमुपस्थितं यदर्थमेवं त्वरितैर्भवद्भिः प्रतिबोधितः अद्य राक्षसराजस्य भयमुत्पाट्ययाम्यहं पातयिष्ये महेन्द्रं मा शातयिष्ये तथा नलम् न ह्यल्पकारणे सुप्तं चोदयिष्यति मां गुरुः तदा ख्यातार्थतत्त्वेन मत्प्रबोधनकारणम् एवं ब्रुवाणं संरब्धं कुम्भकर्णं महाबलं यूपाक्षः सचिवो राज्ञः कृताञ्जलिरुवाचः न ननो देवगतं किञ्चित् भयमस्ति कदाचन मानुषान्न भयं राजंस्तुमुलं सम्प्रधावते न दैत्यदानवेभ्यो वा भयमस्ति हि तादृशं यादृशं मानुषं राजन् भयमस्मानुपस्थितं वानरैः पर्वताकारैर्लङ्केयं परिवारिता सीताहरणसन्तप्ता द्रामान्नस्तुमुलं भयम् एकेन वानरेण यं पूर्वं दग्धा महापुरी कुमारो निहतश्चाक्षः सानुयात्रः सकुञ्जरः स्वयं रक्षोऽधिपश्चापि पौलस्त्यो देवकण्टकः व्रजेति संयुगे मुक्तो रामेणादित्यतेजसा यन्न देवैः कृतो राजा नापि दैत्यैर्नदानवैः कृतः स इह रामेण विमुक्तः प्राणसंशयात् स यूपाक्षवच श्रुत्वा भ्रातुर्युधिपराजयं कुम्भकर्णो विवृत्ताक्षो यूपाक्षमिदमब्रवीत् सर्वमध्येव यूपाक्ष हरिसैन्यं स लक्ष्मणं राघवं चरणे हत्वा पश्चाद् रक्षामि रावणम् राक्षसांस्तर्पयिष्यामि हरीणां मांसशोणितैः रामलक्ष्मणयोश्चापि स्वयं पास्यामि शोणितं तत्तस्य वाक्यं ब्रुवतो निशम्य सगर्वितं रोषविवृद्धदोषं महोदरो नैऋतयोधमुख्यः कृताञ्जलिर्वाक्यमिदं बभाषे रावणस्य वच श्रुत्वा गुणदोषो विमर्श्य च पश्चादपि महाबाहो शत्रून् युधिविजयश्रिसि महोदरवच श्रुत्वा राक्षसैः परिवारितः कुम्भकर्णो महातेजः सम्प्रतस्थे महाबलः तं समुत्थाप्य भीमाक्षं भीमरूपपराक्रमम् राक्षसास्त्वरिता जग्मुः दशग्रीवनिवेशनं ततो गत्वा दशग्रीवमासीनं परमासने ऊचुर्बद्धाञ्जलिपुटाः सर्व एव निशाचराः प्रबुद्धः कुम्भकर्णोऽयं भ्राता ते राक्षसर्षभः
कथं तत्रैव निर्यातो द्राक्षस्येन मिहागतं रावणस्वब्रवीदृष्टो राक्षसांस्तामुपस्थितान् द्रष्टुमेनमिहेच्छामि यथा न्यायञ्च पूज्यतां तथेत्युक्त्वा तु ते सर्वे पुनरागम्य राक्षसाः कुम्भकर्णमिदं वाक्यमूचु रावणचोदिताः द्रष्टुं त्वां काङ्क्षते राजा सर्वराक्षसपुङ्गवः गमने क्रियतां बुद्धिः भ्रातरं सम्प्रहर्षय कुम्भकर्णस्तु दुर्धर्षो भ्रातुराज्ञाय शासनं तथेत्युक्त्वा महाबाहु शयनाद्भुतपातः प्रक्षाल्य वदनं नृट्टः स्नातः परमभूषितः विवाचुस्त्वरयामास पानं बलसमीरणं ततस्ते त्वरितास्तस्य राक्षसा रावणाग्न्या मद्यकुम्भांश्च विविधान् क्षिप्रमेवोपहारयन् पीत्वा घटसहस्रे द्वे गमनायोपचक्रमे ईषत्समुत्कटो मत्स्तेजो बलसमाक्रमः कुम्भकर्णो बलवृट्टः कालान्तकयमोपमः भ्रातुः स भवनं गच्छन् रक्षो गणसमन्वितः कुम्भकर्णः पदन्यासैरकम्पयति मेदिनीं स राजमार्गं वपुषा प्रकाशयन् सहस्ररश्मिर्धरणीमिवांशुभिः जगामदत्राञ्जलिमालयावृतः शतक्रतुर्गेहमिव स्वयंभुवः तं राजमार्गस्थमित्रघातिनं मनोकसस्ते सहसा बहिस्थिताः दृष्ट्वा प्रमेयं गिरिशृङ्गकल्पं वितत्रतुस्ते हरियूथपशालाः केचिच्छरण्यं शरणं स्मरामं व्रजन्ति केचिद्व्यथिताः पतन्ति केचिद्दिशः स्म व्यथिताः प्रयान्ति केचिद्भयार्ता भुवि शेरते स्म तमद्रिशृङ्गप्रतिमं किरीटनं स्पृशन्तमादित्यमिमात्मतेजसा वनौकसः प्रेक्ष्य विवृद्धमद्भुतं भयार्दिता दुद्रुविरेततस्तः इत्यार्षे श्रीमद् रामायणे वाल्मीकिआदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां युद्धकाण्डे कुम्भकर्णप्रबोधो नाम षष्टितमः सर्गः जानकीकान्तस्मरणं जय जय राम राम।